श्रीगोमात्रे नमः। अद्य दिवसः तिथिवारनक्षत्रम् आङ्ग्लेयसंवत्सरप्रकारेण षड्विंशत्यधिकतमद्विसहस्रवर्षः फिब्रवरी मासे 7 दिनाङ्कः शनिवासरः। इदानीं सनातनपञ्चाङ्गप्रकारेण श्रीविश्ववसुनामसंवत्सरे उत्तरायणे शिशिरऋतु माघमासे कृष्णपक्षे बहुलषष्ठीतिथौ स्थिरवासरे चित्तानक्षत्रे एषः शनिवासरः। एषः कलियुगदैवं सप्तगिरिपर्वतनिवासः श्रीनिवासस्य प्रियदिवसः। एषः ख्याति भृगुमहर्षि प्रियकन्यका प्राणनाथः। तस्मिन् दिने कलियुगदोषनिवारणार्थं श्रीनिवासस्य नामस्मरणमुत्तमं। सर्वे जनाः तस्य देवस्य अनुग्रहं प्राप्नुवन्तु। शुभमस्तु तदास्तु। अहं तिरुमलतिरुपतिदेवः श्रीनिवासः प्रीत्यर्थं त्रिनामसम्बन्धित एकं श्लोकं पठामि। वेङ्कटेशं पापभञ्जनं श्रीनिवासं चित्तनिवासकं बालाजीं भवभीतिहरं वन्दे सप्तगिरिनायकम्। यः सर्वाणि पापानि नाशयति तं वेङ्कटेशं, यः सर्वेषां चित्तेषु निवसति तं श्रीनिवासं, यः भवसागरस्य भयं हरति तं बालाजीं, सप्तानां गिरीणां नायकं वन्दे।